जय माँ भारती। समाचार अखिल ब्रह्मांड की भूत भविष्य वर्तमान की अयं PMS समाचार चैनल अस्ति। अत्र भवतां सर्वेषां हार्दिकं स्वागतम्। सम्प्रति वार्ताः सूर्यन्ताम्। प्रवाचिकाः वैष्णवी। अन्तर्राष्ट्रीय जगतः जॉर्जिया पूर्वयूरोपे स्थिते एकः देशः अस्ति। त्रास्कॉर्केसिय क्षेत्रस्य केन्द्रवर्ती पश्चिमे कृष्णसागरस्य दक्षिणपूर्वी तटे एकः राज्यः अस्ति। 1991 पर्यन्तम् अयं जॉर्जिया सोवियत् समाजवादी गणतन्त्रस्य रूपे सोवियत् संघस्य 15 गणतन्त्रेषु एकः आसीत्। अस्य सीमा उत्तरे रूस, पूर्वे अजरबैजान, दक्षिणे अर्मेनिया, तुर्की देशतः च मिलत्। भारतस्य मध्ये अस्य अन्ताराष्ट्रियसम्बन्धः अस्ति। भारतस्य दूतावासः एरिबने अस्ति। जॉर्जियायाः दूतावासः च नवदेहल्याम् अस्ति। चीनी जॉर्जिया अंतर्राष्ट्रीय संबंध अस्ति। चीन देशस्य दूतावासः तबिलिस्याम् अस्ति। जॉर्जियायाः दूतावासः बेजिंगे अस्ति। देश दुनिया केंद्र सर्वकारः अन्तिके क्षणे स्वेच्छा परिवर्तित अनलॉक 3 अपि सम्पुष्यत्। शक्नुवन्ति विद्यालय मेट्रो परिचालनं च। 27 जुलाई मासे प्रसारितं भविष्यति MP बोर्डस्य 12 कक्षायाः परिणामः। बिहारप्रदेशे चलपल्लवनस्य क्षेत्रेषु प्रभावितान् हेलिकॉप्टरेण बोझियसमाज्ञः पट्यते। पर्यावरणः कर्मनाशा नदी झारखंड बिहार उत्तरप्रदेशेषु नीतसृतवती नदी अस्ति। अस्यां राजदेवदरी जलप्रपात हेज्यस्य उन्नत 75 मीटरिति। अस्य इतिहासः अपि अस्ति। कथ्यते त्रिकोणस्य स्वग्राहोरणस्य कथाया सम्बन्धितः अस्ति। अस्य नदीतटे उत्तरप्रदेशस्य चन्दौली जनपदस्य चकियात हसीलस्य पीतपुरस्य महासन्त बनवारीदासस्य समाधिः अस्ति। यः 12 शताब्द्यां महासमाज सुधारकः आसीत्। अस्यां नद्याम् उत्तरप्रदेशस्य बान्धम् अस्ति। मूसाघाट सर्वेषु बृहत् बन्धः अस्ति। अस्य नद्याः तटे नवगढ़स्य प्राचीर चंद्रकांता गृहमपि अस्ति। बनारस राज्यस्य एक निर्माणोपस्थिता अस्ति। इतिहासस्य पूर्णम् अस्ति। इयं नदी बिहार उत्तरप्रदेशौ विभाजितं करोति। महापुरुषः कुरुक्षेत्रे एकः मुग्धः नाम्ना ऋषिः अवसत्। असौ अतिधर्मात्मा जितेन्द्रः आसीत्। असौ सत्यवादी कस्यापि निन्दा न करोत्। अतिथीनां सेवाधर्मस्य व्रतं करोत्। अतिकर्मनिष्ठः तपस्वी महात्मा आसीत्। शीलोच्पृत्या च असौ जीविका अचलत्। 15 दिवसेषु एक द्रोण धान्यं संग्रह अकरोत्। तस्य विष्टिकृताख्यः यज्ञः अकरोत्। 15 दिवसे प्रति अमावास्या पूर्णिमा तिथिं च दर्शपौर्णमास यज्ञः करोत्। यज्ञेषु देवतातिथीन् ददातुं प्रान्त यानि अन्नानि शेषं भवन् तैः सपरिवार निर्वाह अकरोत्। गृहे स्त्री पुत्र स्वयं च सन्ति। त्रयः एकपक्षे एकदिवसे भोजनम् अकुर्वन्। भवतः प्रभावः ईदृशः आसीत् यत् पर्वे देवराज इन्द्रः सदेवतः तस्य यज्ञतः साक्षात् उपस्थितः भूत्वा स्वभागम् अन्यन्। मुनिवृद्धे प्रसन्निधितः अतिथीनाम् अन्नदानम् अददात्। अयमेव भवतः जीवनस्य व्रतः आसीत्। कस्यापि प्रति द्वेषभावना न करोत्। अतिशुद्धभावेन दानं करोत्। अतः असौ द्रोणत्र 15 दिवसानाम् अन्तिके हासं न अभवत्। प्रायः वृद्धिः एव अभवत्। द्वादशतिथिं दृष्ट्वा तत् अन्ये अवश्य वृद्धिः अभवत्। मुगदलदेशे आश्रम बिहारस्य मुगदलपुरे अर्थात् मुंगेरे आसीत्। राज्यः कर्णाटकः। अस्य दिनिवासी लौ-धातोः प्रयोग उत्तरभारतीयानाम् अपेक्षा पारकेव ज्ञापितम्। ईसा पूर्वे 12 शताब्द्याः औजार धारवाड़ जनपदस्य हल्लूरे अमिलत्। ज्ञातः इतिहासे अस्य प्रदेशे उत्तरभारतीयानां शासनम् आसीत्। पार्कनन्दा नाम मठस्य च शासनं तम्।
सातवाहनस्य राज्य उत्तरकर्णाटके विस्तृतमासीत्, यस्योपरान्त् काञ्चीनगरस्य पल्वाण शासनं गच्छत्। पल्वाणां प्रभुत्वं स्थानीयकन्दमानां कोल्करस्य गङ्गाळवंशसमापनं करोत्। कदम्बराजवंशस्य स्थापना 719-755 तमे मयूरशर्मणा नामधेयः ब्राह्मणः अकरोत्। पल्वाणां राजधान्याम् अपमानं सहनोपरान्त् असौ पल्वाणां विरुद्धे विद्रोहः अकरोत्। तत्पश्चात् पर्वती नामे कोकारशर्वणः अतिशक्तिमानः अभवत्। यद्बर्ग गुप्तः अपि तस्य सह वैवाहिकसम्बन्धं स्थापितं करोत्। मन्यते यत् महाकवि कालिदासेन तस्य दरबारस्य यात्रा अकरोत्। गङ्गाराजवंश उप-753 आरम्भ करोत्। उपरान्ते असौ स्वराजधानी उपमैसूर काण्ड्यां स्थापितं करोत्। चालुक्यानाम् आगतपार्क असौ दक्षिणी कर्णाटके एकछत्रराज्यं करोत्। कृषिजगतः टमाटो विश्वे सर्वेषु अधिकं प्रयोगः भूतवत् शाकम् अस्ति। अस्य पुरातन वानस्पतिक नाम लाइकोपोलिस्कन एस्टकोटरम अस्ति। अधुना इदं सोलनं लाइकोपैशिकं कथ्यते। अतः जनाः ईदृशे सन्ति ये टमाटो विना खाद्यं त्यक्तुं कल्पनामपि न कुर्वन्ति। अस्य उत्पत्तिः दक्षिण अमेरिकी इण्डीस् अभवत्। मेक्सिक्याम् अस्य भुनस्य रूपे प्रयोगम् अभवत्। अमेरिकायाः स्पेनिश उपनिवेशतः अभवन्। इदम् अखिलविश्वे विस्तृतम् अभवत्। फलं कदली एकम् ईदृशं फलम् अस्ति यद् अखिलविश्वे उत्पन्नं भवन्ति। रक्तकदली भारते प्रदर्शितं न अस्ति, परन्तु अस्मिन् पोषकतत्त्वस्य उच्चमात्रां प्राप्यते। पीतहरितवर्णस्य च कदलीफले भवन्तः दृश्ये खाद्ये च परं भवान् कदापि रक्तकदलीफलं खाद्य। रक्तकदली ऑस्ट्रेलियादेशे प्राप्यते। अतिरिच्य वेस्ट इंडीज़, मेक्सिको, अमेरिकायाः कतिपयेषु भागेषु अस्य कृषिः भवन्ति। अस्मिन् स्वपङ्गण्य कदलीफलस्य समतोलने अधिकम् अस्ति। बीटा-कैरोटीन् प्राप्यते। अस्य अतिरिच्य इदं विटामिन्तः परिपूर्णं भवन्ति। इदं रक्तस्रावं, रक्तस्य थक्का इति न प्रभवति। इदं कर्कटरोगः दूरं करोति। पुष्पं कर्णिकापुष्पस्य वृक्षं भवान् दृश्यते। अस्य वृक्षः वाटिकायां देवालयस्य पार्श्वे अधिकानि दृश्यन्ते। अस्य वृक्षे पुष्पेभ्यः पूर्णवर्षे पूरितानि भवन्ति। कतिपय जनाः कर्णिकारस्य पुष्पं पूजां पाठ्य उपयोगः क्रियते। आयुर्वेदेन हृद्रोगे, ज्वरे, रक्तविकारे आदिषु पीतकर्णिकस्य उपमानं कर्तुं लाभं प्राप्यते। शरीरस्य भ्रामः रोगाणि यथा वर्णं कुष्ठरोगः सोऽथे अस्य लाभं प्राप्यते। ईदृशः उदरसम्बन्धितानि कष्टानि दूरं भवति। योगः शस्कासनः। शस्कस्य अर्थः खरगोश इति हिन्द्यां भवति। अस्य आसनः कारितं काले व्यक्त्याः शासकः सदृशाकृतिः अभवत्, अतः अयं शासकासनं कथ्यते। अस्य आसनस्य कतिपयविधिना क्रियते। अस्य लाभः हृद्रोगिणां कृते लाभकारः अस्ति। उदरकटिप्रदेशे कुलस्य मेदाल्पं कृत्वा अन्तत् यकृत अग्नाशयं वृकं च ब्रह्मप्रदानं करोति। नियमितेन अभ्यासेन अवसादम् आद्यः मानसिकरोगमपि दूरं भवति। ब्रह्माण्डः कीन्यगणतन्त्रपूर्वीयअफ्रीकायाम् एकः देशः अस्ति। भूमध्यरेखायां महासागरस्य पार्श्वे अस्य देशस्य सीमा उत्तरे इथियोपियायाः, उत्तरपूर्वे सोमालिया, दक्षिणे तंजानिया, पश्चिमे युगाण्डातः मिलति। देशस्य राजधानी माउण्ट केनिया अस्ति। अफ्रीका महाद्वीपस्य द्वितीयः सर्वेषु उच्चपर्वतशिखरः अस्ति। 719 पूर्वयं क्षेत्रम् अधुना किनिख्या ज्ञाते, यः संरक्षितराज्यरूपेण ज्ञाते। देशस्य नाम माउण्ट केनियाम् अभवत्, यत् महत्वपूर्णं भौगोलिक अफ्रीकायाः सर्वेषु उन्नतपर्वतशृङ्खला अस्ति। 719 पूर्वं यं क्षेत्रं किनिख्या ज्ञाते।
तत् ब्रिटिश ईस्ट अफ्रीका संरक्षित राज्य रूपे ज्ञाते। गणित। बीजगणित गणितस्य व्यापक विभागेषु एकः अस्ति। संख्यासिद्धान्त शामिते विश्वसान्द्यः गणितस्य अन्यः बृहत् विवादः अस्ति। येषु सर्वेषु सामान्यरूपे बीजगणितीय प्रतीकः अस्ति। येषु प्रतीकेषु हेजर कर्तुम् अध्ययनः अस्ति। बीजगणित अनुमानत अखिल गणितम् एक सूत्रे कारितम्। आरंभिक समीकरण फलं कृतः समूह रिंग क्षेत्रस्य अध्ययनं मूर्त संकल्पं नौका निर्माणस्य अध्ययनम् आद्यः वस्तूनि अस्य अन्तर्गते आगच्छति। अस्य प्रगत अमूर्त भागम् अमूर्त बीजगणित कथ्यते। आयुर्वेद पत्थरचट्टा एक प्रकारस्य पादपः अस्ति। आयुर्वेद अस्मिन् कतिपय औषधयः गुणानि भवन्ति। वृक्कस्मभिः सङ्कटं दूरं करोति। अयं पादपः खाद्याम्लीयलावणी स्वादिष्टं भवति। अतः अस्य उपयोगः सेवनं कतिपयानि प्रकारेण कर्तुं शक्यते, यथा भवाननेन साकमपि पक्वं कर्तुं शक्यते। आयुर्वेदे अस्य पादपं भस्मपत्री पाषाणभेदपर्णपुटी नाम्ना ज्ञायते। शिक्षा प्रेमालोक मिशन स्कूल इति विद्यालयतः चीनस्य विरुद्धं रक्षासूत्रं निर्माणं कृत्वा विद्यालयस्य छात्राः कृतवन्तः। नित्यपश्चात् रक्षासूत्रं निर्माणं कुर्वन्ति। इमे छात्राः आत्मनिर्भरभारतस्य निर्माणस्य महायज्ञः कुर्वन्ति। ग्रामनगरं चित्तौड़गढ़ भारतस्य राजस्थानराज्यस्य चित्तौड़गढ़ जनपदे एकं नगरम् अस्ति। इदं मेवाड़स्य पुरातनराजधानी अस्ति। भारतस्य महावीरपुत्र महाराणा प्रताप सिंह अत्रस्य राजा आसीत्। महाराणा प्रतापस्य गढ़ वाजिहस्य गढ़ अपि कथ्यते। अद्यस्य प्रमुखघटनाक्रमः 1770 षड्लिथुआनियायाः हिंसायाम् अनेकाः युद्धजनाः हताहताः अभवन्। 1749 चुनावस्य पराजयोत्पन्नात् विन्स्टन् चर्चिलः ब्रिटेनस्य प्रधानमन्त्रीपदेन हस्तान्तरं करोत्। 1759 नीदरलैंड जर्मनी देशस्य सप्तयुद्धं खण्डं क्रियते। 2000 मुम्बईनगरे 24 होरायां 99.5 सेंटीमीटर वृष्टिः अभवत्। परिणामरूप जलप्लावने 5 जनाः हताहताः अभवन्। बिहारे प्लवने 8 लाख जनसंख्या प्रभाविता अभवन्। नदृशे सामुदायिकः पाठशालाः। तापक्रमः पटना 39 डिग्री सेल्सियस, दिल्ली 39 डिग्री सेल्सियस। विविधः अखिल भारतीय आयुर्विज्ञान संस्थानं व एम्स सार्वजनिक व आयुर्विज्ञान महाविद्यालयस्य समूहः अस्ति। अस्मिन् समूहे नवदिल्ली स्थित भारत सर्वेषु पुरातन उत्कृष्ट एम्स स्थानम् अस्ति। अस्य धाराशिला 1993 में अभवत्। अस्य सृजनः च 1996 संसदेशकः अधिनियम माध्यमेन एकस्वस्थित संस्थानं रूपेण संरक्षणे सर्वपक्षस्य उत्कृष्टवान् पोषणं दातुं केन्द्रे अवरोधस्य कारणे हेतु क्रियते। एम्स चौक दिल्ल्याः रिङ्गमार्गे चतुर्मार्गः अस्ति। इदम् अरविन्दमार्ग काटयते। 2012 पूर्व प्रधानमंत्री डॉक्टर मनमोहन सिंह सर्वकारेण एक वर्षे रिकॉर्ड क्षेत्रे 6 संस्थानि भारतस्य विभिन्न राज्येषु उद्घाटिताः अभवन्। 2015 प्रधानमंत्री नरेंद्र मोदी महाभाग अस्मिन् श्रृङ्खलायां 6 अन्य एम्स संस्थानानि अखिल भारते अग्रसरः अभवत्। दूरवर्तिजनानां चिकित्सासुविधाः प्राप्यन्ते। 2000 पर्यन्तं पूर्णराज्येषु एक संस्थानम् उद्घाटितं तत्परः सम्भावितः वर्तते इति वार्ता वैष्णवी विदधातु। स्वस्थं वस प्रसन्नं वस। माँ भारती की जय। शान्तिरन्तरिक्ष गों शान्तिः पृथिवी शान्तिरापः
शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्ति ब्रह्म शान्तिः सर्वगुण शान्ति शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ शान्तिः शान्तिः शान्तिः